श्रीपितृस्तोत्रम् रुचिरुवाच। नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां देवैरपि हि तर्प्यन्ते ये श्राद्धेषु स्वधोत्तरैः। नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः। नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकले रूपहारे रत्नोत्तमैः। नमस्येऽहं पितॄन् भक्त्या येर्चन्ते गुह्यकैर्दिभिः तन्मयत्वेन वाञ्छद्भिर्हृद्दिमात्यन्तिकीं परां। नमस्येऽहं पितॄन् मर्त्यैरर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टं लोकपुष्टिप्रदायिनः। नमस्येऽहं पितॄन् विप्रैरर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः। नमस्येऽहं पितॄन्येव तर्प्यन्तेरण्यवासिभिः वन्यैः श्राद्धैर्यताहारे तपो निर्धूतकल्मषैः। नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः ये संयतात्मनिर्भित्यं संतर्प्यन्ते समाधिभिः। नमस्येऽहं पितॄन् छाद्ये राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवत् लोकद्वये फलप्रदान्। नमस्येऽहं पितॄन् वैश्यैरर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः। नमस्येऽहं पितॄन् छाद्ये शूद्रैरपि च भक्तितः सन्तर्पते जगत्कृष्णं नाम्नाख्याताः सुकालिनः। नमस्येऽहं पितॄन् छाद्ये पाताले ये महासुरैः सन्तर्पन्ते सुधाहारास्त्यक्तदम्भमदैः सदा। नमस्येऽहं पितॄन् छाद्ये अर्चन्ते ये रसातले भोगैरशेषैर्विधिवन् नागैः कामानभीप्सुभिः। नमस्येऽहं पितॄन् छाद्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्रं भोगसम्पत्समन्वितैः। पितॄन् नमस्ये निवसन्ति साक्षाद्ये देवलोके त्वमहीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतीच्छन्तु मयोपनीतम्। पितॄन् नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून्। पितॄन् नमस्ये दिव्ये च मूर्ताः स्वधाभुजः काम्यफलाभिसन्धौ प्रदानशक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्तां इच्छावतां ये प्रदिशन्ति कामान्। सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति। तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्तिर् ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये।
ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो कव्यान्यशेषाणि च यान्यभीष्टान् यतेव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्पा गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरां तेभ्युदगे च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाः शूद्रजनस्य ये च तेस्मिन् समस्ता मम पुष्पगन्धा धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ति काव्यानि शुभाहृतानि तृप्ताश्च ये भूतिस्रजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षासि भूतान्यसुरास्तथोग्रा त्रिर्णाशयन्तु त्वशिवं प्रजानाम् आद्यः सुराणाममरेश पूज्यास् तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निस्वात्ता बर्हिषद आज्यपः सोमपास्तथा व्रजन्तो तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निष्वात्ताः पितृगणाः प्राचीं रक्ष्यन्तु मे दिशं तथा बर्हिषदः पान्तो याम्यां मे पितरः सदा प्रतीचीमाज्यपास्तदा वदुदीचीमपि सोमपाः रक्षो भूतपिशाचेभ्यस्तथैवासुरदोषतः सर्वतः पितरो रक्ष्यां कुर्वन्तो मम नित्यशः विश्वभुगाराध्यो धर्मो धन्यः शुभाननः भूतिदो भूतिकृद्भूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्ध्रः षणिमे ते गणः स्मृताः वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्त ते च गणः स्मृताः महान् महात्मा महितो महिमावान् महाबलः गणः पञ्च तथैवेते पितॄणां पापनाशनाः सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् एकत्रिंशत् पितृगणा येर्व्याप्तमखिलं जगत् त एवात्र पितृगणास्तुष्यन्तो च मदाहितात् रुचिरुवाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां देवैरपि हि तर्प्यन्ते ये श्राद्धेषु स्वधोत्तरैः नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकले रूपहारे रत्नोत्तमे नमस्येऽहं पितॄन् भक्त्या येर्चन्ते गुह्यकैर्दिविः
तन्मयत्वेन वाञ्छद्भिर्हृद्दिमात्यन्तिकीं परां नमस्येऽहं पितॄन्मर्त्यैरर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टं लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रैरर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्येव तर्प्यन्तेरण्यवासिभिः वन्यैः श्राद्धैर्यताहारैस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः ये संयतात्मनिर्भित्यं संतर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् छाद्ये राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवत् लोकद्वये फलप्रदान् नमस्येऽहं पितॄन् वैश्यैरर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितॄन् छाद्ये शूद्रैरपि च भक्तितः सन्तर्पते जगत्कृष्ण नाम्नाख्याताः सुकालिनः नमस्येऽहं पितॄन् छाद्ये पाताले ये महासुरैः सन्तर्पन्ते सुधाहारास्त्यक्तदम्भमदैः सदा नमस्येऽहं पितॄन् छाद्ये अर्चन्ते ये रसातले भोगैरशेषैर्विधिवन् नागैः कामानभीप्सुभिः नमस्येऽहं पितॄन् छाद्ये सर्पैः संतर्पितान् सदा तत्रैव विधिवन्मन्त्रं भोगसम्पत्समन्वितैः पितॄन् नमस्ये निवसन्ति साक्षाद्ये देवलोकेऽथमहीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतीच्छन्तु मयोपनीतं पितॄन् नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन् नमस्ये दिव्ये च मूर्ताः स्वधाभुजः काम्यफलाभिसन्धौ प्रदानशक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्तां इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्तिर् ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो कव्यान्यशेषाणि च यान्यभीष्टान् यतेव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्पा गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरां तेभ्युदगे च पूज्याः
प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाः शूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्धा धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यभितृप्तिहेतोर्स्रन्ति काव्यानि शुभाहृतानि तृप्ताश्च ये भूतिस्रजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षासि भूतान्यसुरास्तथोग्रा त्रिर्णाशयन्तु त्वशिवं प्रजानाम् आद्यः सुराणामरेष पूज्यास् तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निस्वात्ता बर्हिषद आज्यपः सोमपास्तथा व्रजन्तो तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निष्वात्ताः पितृगणाः प्राचीं रक्ष्यन्तु मे दिशं तथा बर्हिषदः पान्तो याम्यां मे पितरः सदा प्रतीचीमाज्यपास्तदा वदुदीचीमपि सोमपाः रक्षो भूतपिशाचेभ्यस्तथैवासुरदोषतः सर्वतः पितरो रक्ष्यां कुर्वन्तो मम नित्यशः विश्वभुगाराध्यो धर्मो धन्यः शुभाननः भूतिदो भूतिकृद्भूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्ध्रः षणिमे ते गणः स्मृताः वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्त ते च गणः स्मृताः महान् महात्मा महितो महिमावान् महाबलः गणः पञ्च तथैवेते पितॄणां पापनाशनाः सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् एकत्रिंशत् पितृगणां येर्व्याप्तमखिलं जगत् त एवात्र पितृगणास्तुष्यन्तु च मदाहितात् रुचिरुवाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां देवैरपि हि तर्प्यन्ते ये श्राद्धेषु षधोत्तरैः नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकले रूपहारे रत्नोत्तमैः नमस्येऽहं पितॄन् भक्त्या येर्चन्ते गुह्यकैर्दिविः तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्यैरर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टं लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रैरर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्येव तर्प्यन्तेरण्यवासिभिः वन्यैः श्राद्धैर्यताहारैस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्
नैष्ठिकैर्धर्मचारिभिः ये संयतात्मनिर्भित्यं संतर्प्यन्ते समाधिभिः। नमस्तेऽहं पितॄंश्चाद्ये राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवत् लोकद्वये फलप्रदान्। नमस्तेऽहं पितॄन् वैश्यैरर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः। नमस्तेऽहं पितॄंश्चाद्ये शूद्रैरपि च भक्तितः संतर्पते जगत्कृष्ण नाम्नाख्याताः सुकालिनः। नमस्तेऽहं पितॄंश्चाद्ये पाताले ये महासुरैः संतर्पन्ते सुधाहारास्त्यक्तदम्भमदैः सदा। नमस्तेऽहं पितॄंश्चाद्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवन् नागैः कामानभीप्सुभिः। नमस्तेऽहं पितॄंश्चाद्ये सर्पैः संतर्पितान् सदा तत्रैव विधिवन्मन्त्र भोगसम्पत्समन्वितैः। पितॄन्नमस्ये निवसन्ति साक्षाद्ये देवलोकेऽथमहीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतीच्छन्तु मयोपनीतं। पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून्। पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधाभुजः काम्यफलाभिसन्धौ प्रदानशक्ताः सकलेप्सितानां विमुक्तिदाये नभिसंहितेषु। तृप्यन्तु तेऽस्मिन् पितरः समस्तां इच्छावतां ये प्रदिशन्ति कामान्। सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति। तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैर्गन्धादिना पुष्टिमितो व्रजन्तु। येषां हुतेऽग्नौ हविषा च तृप्तिर् ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति। तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तु। कव्यान्यशेषाणि च यान्यभीष्टान् यतेव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्पा गन्धाम्बुभोज्येषु मया कृतेषु। दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरां तेभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं। पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाः शूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्धा धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं। सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर् स्रन्ति काव्यानि शुभाहृतानि
तृप्ताश्च ये भूतिस्रजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः। रक्षासि भूतान्यसुरास्तथोग्रा त्रिर्णाशयन्तु त्वशिवं प्रजानाम्। आद्यः सुराणाममरेश पूज्यास् तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः। अग्निस्वात्ता बर्हिषद आज्यपः सोमपास्तथा व्रजन्तो तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया। अग्निष्वात्ताः पितृगणाः प्राचीं रक्ष्यन्तु मे दिशम्। तथा बर्हिषदः पान्तो याम्यां मे पितरः सदा। प्रतीचीमाज्यपास्तदा वदुदीचीमपि सोमपाः। रक्षो भूतपिशाचेभ्यस्तथैवासुरदोषतः। सर्वतः पितरो रक्ष्यां कुर्वन्तो मम नित्यशः। विश्वभुगाराध्यो धर्मो धन्यः शुभाननः। भूतिदो भूतिकृद्भूतिः पितॄणां ये गणा नव। कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः। कल्यता हेतुरन्ध्रः षणिमे ते गणः स्मृताः। वरो वरेण्यो वरदस् तुष्टिदः पुष्टिदस्तथा। विश्वपाता तथा धाता सप्त ते च गणः स्मृताः। महान् महात्मा महितो महिमावान् महाबलः। गणः पञ्च तथैवेते पितॄणां पापनाशनाः। सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूतिदः। पितॄणां कथ्यते चैव तथा गणचतुष्टयम्। एकत्रिंशत् पितृगणा येर्व्याप्तमखिलं जगत्। त एवात्र पितृगणास् तुष्यन्तु च मदाहितात्। रुचिरुवाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां। देवैरपि हि तर्प्यन्ते ये श्राद्धेषु स्वधोत्तरैः। नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः। श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः। नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान्। श्राद्धेषु दिव्यैः सकले रूपहारे रत्नोत्तमे। नमस्येऽहं पितॄन् भक्त्या येर्चन्ते गुह्यकैर्दिभिः। तन्मयत्वेन वाञ्छद्भिर्हृद्दिमात्यन्तिकीं पराम्। नमस्येऽहं पितॄन् मर्त्यैरर्चन्ते भुवि ये सदा। श्राद्धेषु श्रद्धयाभीष्टं लोकपुष्टिप्रदायिनः। नमस्येऽहं पितॄन् विप्रैरर्चन्ते भुवि ये सदा। वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः। नमस्येऽहं पितॄन्येव तर्प्यन्तेरण्यवासिभिः। वन्यैः श्राद्धैर्यताहारैस्तपो निर्धूतकल्मषैः। नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः। ये संयतात्मनिर्भिन्त्यं संतर्प्यन्ते समाधिभिः। नमस्येऽहं पितॄन् चाद्ये राजन्यास्तर्पयन्ति यान्। कव्यैरशेषैर्विधिवत् लोकद्वये फलप्रदान्। नमस्येऽहं पितॄन् वैश्यैरर्चन्ते भुवि ये सदा। स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः। नमस्येऽहं पितॄन् छाद्ये शूद्रैरपि च भक्तितः। सन्तर्पते जगत्कृष्ण नाम्नाख्याताः सुकालिनः।
नमस्तेऽहं पितृच्छाध्ये पाताले ये महासुरैः संतर्पन्ते सुधाहारास् त्यक्तदम्भमदेः सदा नमस्तेऽहं पितृच्छाध्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवन् नागैः कामानभीप्सुभिः नमस्तेऽहं पितृच्छाध्ये सर्पैः संतर्पितान् सदा तत्रैव विधिवन्मन्त्र भोगसम्पत्समन्विते पितॄन्नमस्ये निवसन्ति साक्षाद् देवलोके त्वमहीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतीच्छन्तु मयोपनीतम् पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधाभुजः काम्यफलाभिसन्धौ प्रदानशक्ताः सकलेप्सितानां विमुक्तिदाये नभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्तां इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्तिर् ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो कव्यान्यशेषाणि च यान्यभीष्टान् यतेव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्पा गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरां तेभ्युदगे च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाः शूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्धा धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ति काव्यानि शुभाहृतानि तृप्ताश्च ये भूतिस्रजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षासि भूतान्यसुरास्तथोग्रा त्रिर्णाशयन्तु त्वशिवं प्रजानाम् आद्यः सुराणाममरेश पूज्यास् तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निस्वात्ता बर्हिषद आज्यपः सोमपास्तथा व्रजन्तो तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निष्वात्ताः पितृगणाः प्राचीं रक्ष्यन्तु मे दिशं
तथा बर्हिषदः पान्तो याम्याम्ये पितरः सदा प्रतीचीमाज्यपास्तदं वदुदीचीमपि सोमपाः रक्षो भूतपिशाचेभ्यस्तथैवासुरदोषतः सर्वतः पितरो रक्ष्यां कुर्वन्तो मम नित्यशः विश्वभुगाराध्यो धर्मो धन्यः शुभाननः भूतिदो भूतिकृद्भूतिः पितॄणां ये गणानव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्ध्रः षणिमे ते गणः स्मृताः वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्त ते च गणः स्मृताः महान् महात्मा महितो महिमावान् महाबलः गणः पञ्च तथैवेते पितॄणां पापनाशनाः सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् एकत्रिंशत् पितृगणा येर्व्याप्तमखिलं जगत् त एवात्र पितृगणास्तुष्यन्तो च मदाहितात् रुचिरुवाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां देवैरपि हि तर्प्यन्ते ये श्राद्धेषु स्वधोत्तरैः नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकले रूपहारे रत्नोत्तमे नमस्येऽहं पितॄन् भक्त्या येर्चन्ते गुह्यकैर्दिभिः तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्यैरर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टं लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रैरर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्येव तर्प्यन्तेरण्यवासिभिः वन्यैः श्राद्धैर्यताहारैस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः ये संयतात्मनिर्भिन्त्यं संतर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् चाद्ये राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवत् लोकद्वये फलप्रदान् नमस्येऽहं पितॄन् वैश्यैरर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितॄन् छाद्ये शूद्रैरपि च भक्तितः सन्तर्पते जगत्कृष्णं नाम्नाख्याताः सुकालिनः नमस्येऽहं पितॄन् छाद्ये पाताले ये महासुरैः सन्तर्पन्ते सुधाहारास्त्यक्तदम्भमदैः सदा नमस्येऽहं पितॄन् छाद्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवन् नागैः कामानभीप्सुभिः नमस्येऽहं पितॄन् छाद्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्रं भोगसम्पत्समन्वितैः पितॄन् नमस्ये निवसन्ति साक्षाद् देवलोके त्वमहीतले वा
तथान्तरिक्षे च सुरारिपूज्यास् ते वै प्रतीच्छन्तु मयोपनीतम् पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिव्ये च मूर्ताः स्वधाभुजः काम्यफलाभिसन्धौ प्रदानशक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्तां इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्तिर् ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्र यान्तो कव्यान्यशेषाणि च यान्यभीष्टान् यतेव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्पा गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरां तेभ्युदगे च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाः शूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्धा धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ति काव्यानि शुभाहृतानि तृप्ताश्च ये भूतिस्रजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षासि भूतान्यसुरास्तथोग्रा त्रिर्णाशयन्तु त्वशिवं प्रजानाम् आद्यः सुराणाममरेश पूज्यास् तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निस्वात्ता बर्हिषद आज्यपः सोमपास्तथा व्रजन्तो तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निष्वात्ताः पितृगणाः प्राचीं रक्ष्यन्तु मे दिशं तथा बर्हिषदः पान्तो याम्यां मे पितरः सदा प्रतीचीमाज्यपास्तदा वदुदीचीमपि सोमपाः रक्षो भूतपिशाचेभ्यस्तथैवासुरदोषतः सर्वतः पितरो रक्ष्यां कुर्वन्तो मम नित्यशः विश्वभुगाराध्यो धर्मो धन्यः शुभाननः भूतिदो भूतिकृद्भूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्ध्रः
षणिमेते गणः स्मृताः वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्तैते च गणः स्मृताः महान् महात्मा महितो महिमावान् महाबलः गणः पञ्च तथैवेते पितॄणां पापनाशनाः सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् एकत्रिंशत् पितृगणा यैर्व्याप्तमखिलं जगत् त एवात्र पितृगणास् तुष्यन्तो च मदाहितात्